अथ श्रीनारायणकवचम्। राजोवाच। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवस्तन्ममाख्याहि वर्मनारायणात्मकम्। यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्मा संनह्येदभय आगते। पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसे। मुखे शिरस्यानुपूर्व्यादो ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसो न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषो। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपोमूर्ते मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रप्रेष्ठे। दरारिचर्मासि गदेषु चापा पाषान्दधानोष्टगुणोष्टबाहु। जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथ पारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराः। रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्वृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणप्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते
विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमः भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिणिध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयद् विषामघो नाम्हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो म्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसा स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स विमानो ह्यवाक्षिराः स बालखिल्यवचनात् अस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रप्रेष्ठे दरारिचर्मासि गदेषु चापा पाषान्दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं
दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराः रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्वृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायण प्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमस्समन्ताद्भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिणिध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयत् विषामघो नाम्हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो म्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसा स विमुच्यते
न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स विमानो ह्यवाक्षिराः स बालखिल्यवचनात् अस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रप्रेष्ठे दरारि चर्मासि गदेषु चापा पाषान्दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराः रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्वृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायण प्रहण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमः समन्ताद्भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिणिध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयत् विषामघोनां हर पापचक्षुषां
यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो म्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसा स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स विमानो ह्यवाक्षिराः सबालखिल्यवचनात् अस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रप्रेष्ठे दरारिचर्मासि गदेषु चापा पाषान्दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराः रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्वृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः
द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायण प्रहण उदात्त शक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमस्समन्ताद्भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिणिध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयत् विषामघोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्योऽभूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो म्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स विमानो ह्यवाक्षिराः स बालखिल्यवचनात् अस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि
मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रप्रेष्ठे दरारिचर्मासि गदेषु चापा पाषान्दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतुमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्वृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायण प्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमः भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिणिध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्योऽभूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो म्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं
भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसा स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स विमानो ह्यवाक्षिराः स बालखिल्यवचनात् अस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीनारायणकवचं श्रीनारायणार्पणमस्तु। अथ श्रीबृहस्पतिकवचं विनियोगः। अस्य श्रीबृहस्पतिकवचस्तोत्रमन्त्रस्य ईश्वरऋषिः अनुष्टुप्छन्दः गुरुर्देवता गम्बीजं श्रीशक्तिः क्लीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु
मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत्कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरा सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत्कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरा सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत्कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरा सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत्कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरा सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं
बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य
ऊरो मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरा सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्रीब्रह्मयामलोक्तं बृहस्पतिकवचं श्रीबृहस्पतिदेवार्पणमस्तु। अथ श्रीबृहस्पतिस्तोत्रं विनियोगः। अस्य श्रीबृहस्पतिस्तोत्रस्य गृह्समदृशिः अनुष्टुप्-छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः
तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः
जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारका दयाकरः सौम्यमूर्तिः सुरार्च्यः कुङ्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः श्रीस्कन्दपुराणे बृहस्पतिस्तोत्रम् श्रीबृहस्पतिदेवार्पणमस्तु।